बध्नीमो वयमञ्जलिं प्रतिदिनं बन्धच्छिदे देहिनां कन्दर्पागमतन्त्रमूलगुरवे कल्याणकेळीभुवे कामाक्ष्याः घनसारपुञ्जरजसे कामद्रुहश्चक्षुषां मन्दारस्तबकप्रभा मदमुषे मन्दस्मितज्योतिषे सध्री चेन्नवमल्लिकासु मनसां नासाग्रमुक्तामणेः आचार्याय मृणालकाण्डमहसां नैसर्गिकाय द्विषे स्वर्धुन्या सह युध्वने हिमरुचेरर्धासनाध्यासिने कामाक्ष्याः स्मितमञ्जरीधवళिमात् अद्वैताय तस्मै नमः। कर्पूरद्युतिचातुरीम् अतितराम् अल्पीयसीं कुर्वती दौर्भाग्योदयमेव संविदधति दौशाकरीणां त्विषां शुल्लानेव मनोज्ञमल्लिनिकरान् फुल्लानपि व्यञ्जति कामाक्ष्याः मृदुलस्मितां शुलहरी कामप्रसूरस्तु मे। या पीनस्तनमण्डलोपरि लसत्कर्पूरलेपायते या नीलेक्षणरात्रिकान्तिततिषु ज्योत्स्ना प्ररोहायते या सौन्दर्यधुनीतरङ्गततिषु व्यालोलहंसायते कामाक्ष्याः शिशिरीकरोतु हृदयं सा मे स्मितप्राचुरी। येषां गच्छति पूर्वपक्षसरणिं कौमुद्वतश्वेतिमा येषां सन्ततमारुरुक्षति तुलाकक्ष्यां शरच्चन्द्रमाः येषामिच्छति कम्बुरप्यसुलभाम् अन्तेव सत्प्रक्रियां कामाक्ष्याः ममतां हरन्तु मम ते हासत्विषाम् अङ्कुराः। आशासीमसु।